अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। अथ तृतीयो मन्त्रः। स ईक्षत इमेनु लोकाः लोकपालान् सृजायि सोऽध्य एव पुरुषं समुत्सृज्यामूर्च्छयत्। सः पुनः ईक्षत। सः ईक्षत भोगस्थानस्य सृष्टिरभूत्। इदानीं ये भोगं कुर्वन्ति जीवाः तेषां सर्जनं कुर्यात् खलु। अन्तरिक्षलोकः, पृथिवीलोकः, अन्यो लोकः, सर्वोऽपि लोकः आश्रयस्थानमेव। केषाम् आश्रयस्थानं? जीवानां। ये च जीवाः तस्य परमपुरुषस्य आत्मनः आदिकारणभूतस्य अंशभूताः एव। अतः तेषां कृते एकः सदवकाशः देयः खलु। तेषामपि सर्जनं स्वयमेव करोति। तत्रापि परमपुरुषस्य अनितरसाधारणं सामर्थ्यं स्वयमेव बहु भवति। अतः स्वयमेव परमपुरुषः स्वीय विशेषणभूतान् एतान् जीवान् सूक्ष्मान् विस्तृतान् करोति। स्वीयानेव विस्तृतरूपेण उत्पादयति, विस्तारयति। स्व अंशभूतान् स्वशरीररूपेण विद्यमानान् इमान्। अतः सः पुनः ऐक्षत। भोगस्य कृते स्थानसृष्ट्यनन्तरं लोकाः सृष्टाः। लोकसृष्ट्यनन्तरम् अचेतनसृष्टिः अभूत्। इदानीं चेतनानां सृष्टिः। येषां लोकानां लोकपालकानां च सृष्टिम् अहं करवै कर्तुम् उद्युक्तो भवानि इति स्वयं संकल्पं पुनः करोति। लोकानां पालकान् अहं सृजै इति संकल्पमकुरुत। स ईक्षत इमेनु लोकाः लोकपालान्। उ इति एवकारार्थे लोकपालानपि एष एव सर्जनं करोति। ये इदानीं राजानः इत्येवं रूपेण भवन्ति, अधिकारिणः इति भवन्ति, प्रजाप्रभवः इत्येवं रूपेण भवन्ति, नियामकरूपेण लोकेऽपि भवन्ति, तेषामपि सृष्टिं सः परमपुरुषः एव स्वयं करोति। स्वयं तादृश ईश्वरादिरूपेण भवति। सः अत एव वदति खलु विश्वरूपाध्यायानन्तरम् अहमेव एतत् इति। तदानीं लोके प्रजानां मध्ये राजारूपेण अहमेव भवामि इत्येवं रूपेणापि उपपादयति। अतः लोकपालकरूपेण स एव भवति। अतः यत्र क्वापि वयं लोकपालकरूपेण राज्ञाम् उपपादनं कुर्मः, सः राजा तु प्रभुः, राजा तु ईश्वरः, नाम ईश्वरस्यैव अंशरूपेण विद्यमानः इत्येतस्मिन् अर्थे एव वदामः। नाम परमपुरुषः परमात्मा एव अत्र तत्र सर्वत्रापि राज्येषु राजारूपेण अवतीर्य नियमनादिकं करोति। अधिकारिरूपेण प्रजाराजारूपेण च नियमनादिकं करोति इत्यर्थः। भगवदिच्छया एव भगवदनुज्ञातः एव इमे राजानः अपि लोकपालकाः सृष्टाः भवन्ति।
लोकान् पालयितुम् अस्मत्कृते आश्रयस्थानरूपेण विद्यमानानां विविधराज्यानां पालनार्थं विविधमण्डलानां पालनार्थं सः सृष्टो भवति इत्यभिप्रायः। अतः एतदेव अत्र दर्शयति स्पष्टरूपेण। येषां लोकानां लोकपालकानां सृजै इति सङ्कल्पम् अकुरुत सोऽद्भ्येव पुरुषं समुद्धृत्य मूर्च्छयत्। किम् अकरोत् इति चेत् सः अपशब्दो उपलक्षितेभ्यः पञ्चभ्यः भूतभ्यः एव शिरः पाण्यादिविशिष्टं पुरुषादिकं सर्जनमकरोत्। सः परमपुरुषः किं करोति इति चेत् पितृद्वारा मातुः गर्भं प्रविश्य तत्रैव भूत्वा किं करोति भूतपञ्चकं वर्तते खलु जलादिकं जलं वायुः अग्निः आकाशम् इत्येवं रूपेण विद्यमानं तत्तत्त्वमेव जलादितत्त्वमेव एकीकृत्य पिण्डरूपेण तत्रैव करः पाणिः शिरः चक्षुः नासिका उदरं पादः इत्यादि रूपेण एक आकार विशिष्टं पिण्डादिकं तत्र सर्जनं करोति। स एव करोति इत्येतत् स्पष्टयितुम् अत्र वदति सः अद्भ्य एव समुद्धृत्य अमूर्च्छयत्। नाम तत्कृते जीवचैतन्यम् अयच्छत्। कुत्र गर्भे तदेव स्पष्टयति। पञ्चभ्यः भूतेभ्यः शिरः पाण्यादिमन्तं शिरः पाणिः इत्यादि विशिष्टं पुरुषं कर्तुं समुद्धृत्य किम् अद्भ्यः एव समुद्धृत्य नाम जलेभ्यः एव समुद्धृत्य केवलं जले न भवति। जलेभ्यः इति चेत् जलेतरेभ्यः सर्वे जलम् अन्येषामपि उपलक्षणं जलं पृथिवी अन्तरिक्षं नाम आकाशतत्त्वं वायुतत्त्वम् इत्येतेभ्यः एव तत्त्वेभ्यः समुपादाय अमूर्च्छयते पिण्डं कृतवान् इत्येतस्मित्यर्थः। तदेव अत्र सुबोधिन्यापि उपवारे पश्यन्तु लोकान् उक्तान् सृष्ट्वा पुनः ऐक्षत लोकान् किमिति सङ्कल्पितवान् किमिति इमेनु लोकाः सृष्टाः अथ लोकपालान् सृजै लोकाः सृष्टाः आश्रयस्थानरूपेण भोगस्थानं तु सृष्टं तर्हि एते जीवाः सृष्टव्याः। अतः स्पष्टयति लोकपालकाः ये वर्तन्ते लोकान् पालयन्ति इमे खलु अतः तान् सर्जनं लोकपालरहिताः लोकाः हि विनश्येयुः। यदि लोकपालाः एव न भवन्ति तर्हि लोकः नष्टो भवति। ग्रामे जनाः एव न भवन्ति तर्हि ग्रामो नष्टो भवति। गृहे प्रजाः न भवन्ति जनाः न भवन्ति यजमानः न भवति तर्हि गृहं नष्टं भवति। विद्यालये विद्यार्थिनः न भवन्ति तर्हि विद्यालयः नष्टो भवति। विद्यालये केवलम् अध्यापकाः भवन्ति चेत् विद्यालयः सृष्टो भवति वा न भवति। विद्यालये विद्यायाम् अर्जितुं विद्यमानाः नियमिताः ये परं विद्यार्थिनः ते भवेयुः तदानीमेव सः परिपालितो भवति। अन्यथा विद्यालयः अपि रुग्णालयः भवति यथा इदानीम् अभवत्। अतः विद्यालयस्य विद्यालयरूपेण रक्षणीयं चेत् तदध्येतारः तत्र भवेयुः। लोकः रक्षितः भवेत् चेत् तत्र लोकानां जनानां सृष्टिः उपस्थितिः भवेत्। तद्रहितः लोकः लोक एव न भवति विनष्टो भवति। अतः स्पष्टयन्ति लोकपालरहिताः लोकाः हि विनश्येयुः। अतः एवं संकल्प्य सः परमात्मा अद्भ्य इत्युपलक्षकं भूतानाम् इत्यर्थः। सर्वेषां पंचानां भूतानां पुरस्तात् कथं सृजति पंचीकृतेभ्यः भूतेभ्यः पंचीकरणप्रक्रियया। यदि अस्माकं देहादिकं
तर्हि तत्र पृथिवीभागः अर्धः अन्यस्मिन् भागचतुष्टये भूतचतुष्टयं जलादिकम् इत्येवं रूपेण पञ्चीकृतप्रक्रियया एव अतः तदेव स्पष्टयन्ति भाष्यकाराः पश्यतु तत्र परमाद्भ्यः एव पञ्चीकृतेभ्यः एव भूतेभ्यः अद्भ्यः एव सत्पुरुषं पुरुषाकृतिं करपाण्यादि शिरः पाण्यादि विशिष्टं पुरुषाकृतिं समुद्धृत्य संकल्पमात्रेणैव समुत्पाद्य केवलं संकल्पमेव करोति झटिति सर्वं सृष्टं भवति संकल्पमात्रेणैव संकल्पे एव विलम्बः तदेव कुतः सः सर्वज्ञः कुतः सः सर्वशक्तिमान् अतः सः केवलं संकल्पेनैव सर्वं सृष्टुं शक्नोति यथा अस्माकम् अपि किमपि सामर्थ्यं वर्तते तर्हि वयम् इच्छां कृत्वा सृष्टुं शक्नुमः यदि अस्मासु सामर्थ्यं नास्ति तर्हि वयम् इच्छां कुर्मः चेदपि सृष्टुं न शक्नुमः परमपुरुषः इच्छां करोति चेत् सर्वं सृष्टुं शक्नोति यतोहि सः सर्वशक्तः सः सर्वं जानाति अपि अतः सर्वशक्तः सः संकल्पमात्रेणैव सर्वं सृष्टिं करोति इत्यभिप्रायः तदभिप्रायेणैव तत्र उपपादयति पुरुषाकृतिं संकल्पमात्रेणैव अमूर्च्छयते स्वात्मक जीवानुप्रवेश आधानेन उच्छ्राय विशिष्टमकरोति नाम अमूर्च्छयते मुमूर्च्छा विशिष्टः यथा भवेत् तथा उच्छ्रायं प्राप्नुयात् वृद्धिं प्राप्नुयात् तथा करोति पुरुषं सृष्ट्वा कथम् इति स्पष्टयति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी नामव्याकरणं रूपव्याकरणम् एतस्य कृते एतादृशं पृथु बृध्नोदरादिविशिष्टं शरीरम् एतस्य कृते कृश उदरादिविशिष्टं शरीरम् एतस्य कृते निद्रादिविशिष्टं शरीरम् अन्यस्य कृते भोगादिविशिष्टं शरीरम् अपरस्य कृते उदासीनवदासीनविशिष्टं शरीरम् इत्यादि रूपेण भिन्न भिन्न रीत्या तत्तत् प्रकृति तत्तत् पूर्वजन्म संस्कारादिकम् अनाद्यविद्या सम्बन्धादिकं तदाधारेण सर्वमपि आकारादिकं तत्र परमपुरुषः स्वयमेव कथम् एतस्य कृते एषः आकारः एतस्य कृते एतन्नाम नामव्याकरणं रूपव्याकरणम् उभयमपि स्वयं परमपुरुषः अनेन जीवेन सह अन्तः प्रविश्य करोति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्याद्युक्तरीत्या अतः तत् स्पष्टयति स्वात्मक जीवानुप्रवेश आधारेण उच्छ्राय विशिष्टमकरोत् अवर्धयत् उच्छ्राय विद्येत् वृद्धिं यथा प्राप्नुयात् तथा गर्भावस्थायां पिण्डरूपेण यथा भवति तथैव स्थापयति वा न सः गर्भावस्थायां स्थापितं क्रमेण वृद्धिं प्राप्नुयात् दीर्घ पृथु बृध्नोदरादि अभिषेक शरीरादि विशिष्टं यथा भवेत् तथा करोति भगवान् परमपुरुषः एवं रूपेण अवर्धयति इत्यर्थः असति जीवानुप्रवेशे शिरःपाण्यादिलक्षणः पिण्डविशेषो अपक्षीयते जीवस्य तस्य परमपुरुषेण सह अनुप्रवेशो नास्ति चेत् सः पिण्डः उच्छ्रायमेव न प्राप्नोति तत्रैव अपगच्छति नाम नष्टो भवति जीवानुप्रवेशे सत्येव पिण्डः उच्छ्रायं प्राप्नोति अतएव मातुः गर्भे अनेके जीवाः तत्र योग्याः पृष्टाः भवन्ति परन्तु यत्र जीवानुप्रवेशः परमपुरुषस्य भवति स एव उच्छ्रायस्थितिं प्राप्य पिण्डाकारं प्राप्य करः शिरः पाणिः इत्यादि आकारादिकं प्राप्य मन्दं मन्दं वृद्धिं प्राप्य शिशुरूपेण बहिरागत्य बाल्यावस्था युवावस्था प्रौढावस्था इत्येवं रूपेण अवाप्य दीर्घ पृथु वृद्धोदरादि विशिष्ट शरीर विशिष्टः सुन्दर आकार विशिष्टः एवं रूपेण
एषः सृष्टो भवति इत्यर्थः। अतः तत् स्पष्टयति जीवानुप्रवेशे सत्येव एतद्भवति। तन्नास्ति चेत् परमपुरुषस्य अनुप्रवेशो नास्ति चेत् पिण्डविशेषः अपक्षीयते उपचीयते पूर्णरूपेण विशीर्णं भवति नष्टप्रायं भवति इत्यर्थः इति। सोऽयं समष्टिपुरुषः हिरण्यगर्भः। सः कः इत्येत् समष्टिपुरुषः। सः व्यष्टिरूपेण समष्टिरूपेणापि सर्वत्रापि अयं परमपुरुषः भूत्वा सृष्टिं करोति इत्यर्थः इति। सः कः इत्येत् तस्य कृते हिरण्यगर्भः इत्येवं रूपेण नाम इति। तत्तादृश समष्टिपुरुष सृष्टिरूपेण उच्यमानं सृष्टिम् अत्र पुनः अकथयत्। स ईक्षत इमेषु लोकान् सोऽध्य पुरुषं समुद्धृत्यामूर्च्छयत्। पुरुषे पुरुषे सृष्टिः व्यष्टिसृष्टिः। सः कः पुरुषरूपेण सृष्टिं प्राप्तवान् इति चेत् समष्टिपुरुषः सः हिरण्यगर्भः अस्ति खलु। स एव एवं रूपेण व्यक्तिरूपेण सर्जनं प्राप्तवान् इत्यर्थः इति। तदग्रे तमभ्यतपत् तस्याभितप्तस्य मुखं निरभिद्यत यथाण्डम् इति। तदग्रिम लोकपालसृष्टिः कथं भवति इत्येतदपि पुनः अग्रे दर्शयति। तत् अग्रिमे वर्गे आलोकयामः।